श्रीगणेशाय नमः। अथ श्री विष्णुपंजर स्तोत्र। ओम अस्य श्री विष्णुपंजर स्तोत्र मंत्रस्य नारद ऋषिः अनुष्टुप् छन्दः। श्री विष्णुः परमात्मा देवता। अहं बीजं सोऽहं शक्तिः। ओम ह्रीं कीलकं मम सर्वदेहरक्षणार्थं जपे विनियोगः। नारद ऋषये नमः। मुखे श्री विष्णु परमात्मा देवतायै नमः। हृदये अहं बीजाय गुह्ये सोऽहं शक्तिः पादयोः। ओम ह्रीं कीलकं पादाग्रे। ओम ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः इति मन्त्रः। ओम ह्रां अङ्गुष्ठाभ्यां नमः। ओम ह्रीं तर्जनीभ्यां नमः। ओम ह्रूं मध्यमाभ्यां नमः। ओम ह्रैं अनामिकाभ्यां नमः। ओम ह्रौं कनिष्ठिकाभ्यां नमः। ओम ह्रः करतलकरपृष्ठाभ्यां नमः इति करन्यासः। अथ हृदयादिन्यासः। ओम ह्रां हृदयाय नमः। ओम ह्रीं शिरसे स्वाहा। ओम ह्रूं शिखायै वषट्। ओम ह्रैं कवचाय हुम्। ओम ह्रौं नेत्रत्रयाय वषट्। ओम ह्रः अस्त्राय फट् इति अङ्गन्यासः। अहं बीजप्राणायामं मन्त्रत्रयेण कुर्यात्। अथ ध्यानम्। परं परस्मात् प्रकृतेरनादिम् एकं निविष्टं बहुधा गुहायां सर्वालयं सर्वचराचरस्थं नमामि विष्णुं जगदेकनाथम्। अथ स्तोत्रम्। ओम विष्णुपंजरकं दिव्यं सर्वदुष्टनिवारणम् उग्रतेजो महावीर्यं सर्वशत्रुनिकृन्तनं त्रिपुरं दहमानस्य हरस्य ब्रह्मणोदितं तदहं सम्प्रवक्ष्यामि। आत्मरक्षाकरं नृणां पादौ रक्षतु गोविन्दो जङ्घे चैव त्रिविक्रमः। ऊरू मे केशवः पातु कटिं चैव जनार्दनः। नाभिं चैवाच्युतः पातु गुह्यं चैव तु वामनः। उदरं पद्मनाभश्च पृष्ठं चैव तु माधवः। वामपार्श्वं तदा विष्णुर्दक्षिणं मधुसूदनः। बाहू वै वासुदेवश्च हृदि दामोदरस्तथा। कण्ठं रक्षतु वाराहः कृष्णश्च मुखमण्डलं। माधवः कर्णमूले तु ऋषिकेशश्च नासिके। नेत्रे नारायणो रक्षेत् ललाटं गरुडध्वजः। कपोलौ केशवो रक्षेत् वैकुण्ठः सर्वतो दिशां। श्रीवत्साङ्कश्च सर्वेषाम् अङ्गानां रक्षको भवेत्। पूर्वस्यां पुण्डरीकाक्ष आग्नेयां श्रीधरस्तथा। दक्षिणे नारसिंहश्च नैरृत्यां माधवोऽवतु। पुरुषोत्तमो मे वारुण्यां वायव्यां च जनार्दनः। गदाधरस्तु कौवेर्याम् ईशान्यां पातु केशवः। आकाशे च गदा पातु पाताले च सुदर्शनम्। सन्नद्धः सर्वगात्रेषु प्रविष्टो विष्णुपञ्जरः। विष्णुपञ्जरविष्टोऽहं विचरामि महीतले। राजद्वारे पथे घोरे संग्रामे शत्रुसङ्कटे। नदीषु च रणे चैव चोरव्याघ्रभयेषु च। डाकिनी प्रेतभूतेषु भयं तस्य न जायते। रक्ष रक्ष महादेव रक्ष रक्ष जनेश्वर। रक्षन्तु देवताः सर्वा ब्रह्म विष्णु महेश्वराः। जले रक्षतु वाराहः स्थले रक्षतु वामनः। अटव्यां नारसिंहश्च सर्वतः पातु केशवः। दिवा रक्षतु मां सूर्यो रात्रौ रक्षतु चन्द्रमाः।
पन्थानं दुर्गमं रक्षेत् सर्वमेव जनार्दनः रोगविघ्नहतश्चैव ब्रह्मः गुरुतल्पगः स्त्रीहन्ता बालघाती च सुरापो वृषलीपतिः मुच्यते सर्वपापेभ्यो यः पठेन्नात्र संशयः अपुत्रो लभते पुत्रं धनार्थी लभते धनं विद्यार्थी लभते विद्यां मोक्षार्थी लभते गतिम् आपदो हरते नित्यं विष्णुस्तोत्रार्थसम्पदा यस्त्विदं पठते स्तोत्रं विष्णुपञ्जरमुत्तमं मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति गोसहस्रफलं तस्य वाजपेयशतस्य च अश्वमेधसहस्रस्य फलं प्राप्नोति मानवः सर्वकामं लभेदस्य पठनान्नात्र संशयः जले विष्णुः स्थले विष्णुर्विष्णुः पर्वतमस्तके ज्वालामालाकुले विष्णुः सर्वं विष्णुमयं जगत् अथ श्री शालिग्राम स्तोत्रम् अस्य श्री शालिग्राम स्तोत्र मंत्रस्य श्री भगवान् ऋषिः नारायणो देवता अनुष्टुप् श्री शालिग्राम स्तोत्र मंत्र जपे विनियोगः। युधिष्ठिर उवाच श्रीदेवदेवदेवेश देवतार्चनमुत्तमं तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तम। श्रीभगवानुवाच गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे 10 योजन विस्तीर्णा महाक्षेत्रवसुन्धरा शालग्रामो भवेद्देवो देवी द्वारावती भवेत् उभयोः संगमो यत्र मुक्तिस्तत्र न संशयः शालिग्रामशिला यत्र द्वारावती शिला उभयोः संगमो यत्र मुक्तिस्तत्र न संशयः आजन्मकृत पापानां प्रायश्चित्तं य इच्छति शालिग्रामशिलावारि पापहारि नमोस्तुते अकालमृत्युहरणं सर्वव्याधिविनाशनं विष्णोः पादोदकं पीत्वा शिरसा धारयाम्यहं शङ्खमध्ये स्थितं तोयं भ्रामितं केशवोपरि अङ्गलग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत् स्नानोदकं पिबेन्नित्यं चक्राङ्कितशिलोद्भवं प्रक्षाल्य शुद्धं तत्तोयं ब्रह्महत्यां व्यपोहति अग्निष्टोमसहस्राणि वाजपेयशतानि च सम्यक् फलमवाप्नोति विष्णोर्नैवेद्यभक्षणात् नैवेद्ययुक्तां तुलसीं च मिश्रितां विशेषतः पादजलेन विष्णोः योष्णाति नित्यं पुरतो मुरारेः प्राप्नोति यज्ञायुतकोटिपुण्यम् खण्डिताः स्फुटिता भिन्ना वह्निदग्धास्तथैव च शालिग्रामशिला यत्र तत्र दोषो न विद्यते न मन्त्रः पूजनं नैव न तीर्थं न च भावना न स्तुतिर्नोपचारश्च शालिग्रामशिलार्चने ब्रह्महत्यादिकं पापं मनोवाक्कायसम्भवं शीघ्रं नश्यति तत्सर्वं शालिग्रामशिलार्चनात् नानावर्णमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं नारायणोद्भवो देवश्चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम् कृष्णे शिलातले यत्र सूक्ष्मं चक्रं च दृश्यते सौभाग्यं सन्ततिं धत्ते सर्वसौख्यं ददाति च वासुदेवस्य चिह्नानि दृष्ट्वा पापैः प्रमुच्यते श्रीधरः सुकरे वामे हरिद्वर्णस्तु दृश्यते वराहरूपिणं देवं कूर्माङ्गैरपि चिह्नितं गोपदं तत्र दृश्येत वाराहं वामनं तथा पीतवर्णं तु देवानां रक्तवर्णं भयावहं नारसिंहो भवेद्देवो
मोक्षदं च प्रकीर्तितं शङ्खचक्रगदाकूर्मः शङ्खो यत्र प्रदृश्यते शङ्खवर्णस्य देवानां वामे देवस्य लक्षणं दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं पूर्णद्वारेण संकीर्णा पीतरेखा च दृश्यते छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः चिपिटे च महादुःखं शूलाग्रे तूरणं ध्रुवं ललाटे शेषभोगस्तु शिरोपरि शुकाञ्चनं चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणं वामपार्श्वे च वै चक्रे कृष्णवर्णस्तु पिङ्गलं लक्ष्मीनृसिंहदेवानां पृथग्वर्णस्तु दृश्यते लम्बोष्ठे च दरिद्रं स्यात् पिङ्गले हानिरेव च लग्नचक्रे भवेद्व्याधिर्विदारे मरणं ध्रुवं पादोदकं च निर्माल्यं मस्तके धारयेत् सदा विष्णोर्दृष्टं भक्षितव्यं तुलसीदलमिश्रितं कल्पकोटिसहस्राणि वैकुण्ठे वसते सदा शालिग्रामशिलाबिन्दुर्हत्याकोटिविनाशनः तस्मात् सम्पूजयेद्ध्यात्वा पूजितं चापि सर्वदा शालिग्रामशिलास्तोत्रं यः पठेच्च द्विजोत्तमः स गच्छेत् परमं स्थानं यत्र लोकेश्वरो हरिः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति दशावतारो देवानां पृथग्वर्णस्तु दृश्यते ईप्सितं लभते राज्यं विष्णुपूजामनुक्रमात् कोट्यो हि ब्रह्महत्यानाम् अगम्यागम्यकोटयः ताः सर्वा नाशमायान्ति विष्णुनैवेद्यभक्षणात् विष्णोः पादोदकं पीत्वा कोटिजन्माघनाशनं तस्मादष्टगुणं पापं भूमौ बिन्दुनिपातनात् अथ श्रीवराह स्तोत्रम् चिदानन्दघनं शुद्धं विश्वमङ्गलकारकं मोक्षहेतुं हि तं विष्णुं वन्दे वाराहरूपिणं नेति नेति श्रुतिर्ब्रूते यस्य रूपं विनिर्णयन् परब्रह्महितं विष्णुं वन्दे वाराहरूपिणं तत्त्वमसीति वक्तारम् आविर्भूतं जगत्पतिं श्रीसद्गुरुं हितं विष्णुं वन्दे वाराहरूपिणं रसातलगतां भूमिं गजः कमलिनीमिव उद्दधारहि तं विष्णुं वन्दे वाराहरूपिणम् अवधीयो हिरण्याक्षं विश्वकण्टकराक्षसं विश्वपालहितं विष्णुं वन्दे वाराहरूपिणं धर्मोद्धारावतारोऽयं सज्जनावनहेतुकं जगत्पतिं हितं विष्णुं वन्दे वाराहरूपिणम् अत्यन्तकरुणासान्द्रं जगदुद्धारकं परं भवतारं हि तं विष्णुं वन्दे वाराहरूपिणं सदैवाक्लिष्टकर्माणं जगतस्थितिहेतवे भवनौकां हि तं विष्णुं वन्दे वाराहरूपिणं श्रीविष्णुदेवार्पणमस्तु। ॐ विष्णुपञ्जरकं दिव्यं सर्वदुष्टनिवारणम् उग्रतेजो महावीर्यं सर्वशत्रुनिकृन्तनं त्रिपुरं दहमानस्य हरस्य ब्रह्मणोदितं तदहं सम्प्रवक्ष्यामि आत्मरक्षाकरं नृणां पादौ रक्षतु गोविन्दो जङ्घे चैव त्रिविक्रमः ऊरू मे केशवः पातु कटिं चैव जनार्दनः नाभिं चैवाच्युतः पातु गुह्यं चैव तु वामनः उदरं पद्मनाभश्च पृष्ठं चैव तु माधवः वामपार्श्वं तदा विष्णुर्दक्षिणं मधुसूदनः बाहू वै वासुदेवश्च हृदि दामोदरस्तथा कण्ठं रक्षतु वाराहः कृष्णश्च मुखमण्डलं माधवः कर्णमूले तु ऋषिकेशश्च नासिके नेत्रे नारायणो रक्षेत्
ललाटं गरुडध्वजः कपोलौ केशवो रक्षित् वैकुण्ठः सर्वतो दिशां श्रीवत्साङ्कश्च सर्वेषाम् अङ्गानां रक्षको भवेत् पूर्वस्यां पुण्डरीकाक्ष आग्नेयां श्रीधरस्तथा दक्षिणे नारसिंहश्च नैररित्यां माधवो वतु पुरुषोत्तमो मे वारुण्यां वायव्यां च जनार्दनः गदाधरस्तु कौवीर्याम् ईशान्यां पातु केशवः आकाशे च गदा पातु पाताले च सुदर्शनं सन्नद्धः सर्वगात्रेषु प्रविष्टो विष्णुपञ्जरः विष्णुपञ्जरविष्टोऽहं विचरामि महीतले राजद्वारे पथे घोरे संग्रामे शत्रुसङ्कटे नदीषु च रणे चैव चोरव्याघ्रभयेषु च डाकिनी प्रेतभूतेषु भयं तस्य न जायते रक्ष रक्ष महादेव रक्ष रक्ष जनेश्वर रक्षन्तु देवताः सर्वा ब्रह्म विष्णु महेश्वराः जले रक्षतु वाराहः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः दिवा रक्षतु मां सूर्यो रात्रौ रक्षतु चन्द्रमाः पन्थानं दुर्गमं रक्षेत् सर्वमेव जनार्दनः रोगविघ्नहतश्चैव ब्रह्मः गुरुतल्पगः स्त्रीहन्ता बालघाती च सुरापो वृषलीपतिः मुच्यते सर्वपापेभ्यो यः पठेन्नात्र संशयः अपुत्रो लभते पुत्रं धनार्थी लभते धनं विद्यार्थी लभते विद्यां मोक्षार्थी लभते गतिम् आपदो हरते नित्यं विष्णुस्तोत्रार्थसम्पदा यस्त्विदं पठते स्तोत्रं विष्णुपञ्जरमुत्तमं मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति गोसहस्रफलं तस्य वाजपेयशतस्य च अश्वमेधसहस्रस्य फलं प्राप्नोति मानवः सर्वकामं लभेतस्य पठनान्नात्र संशयः जले विष्णुः स्थले विष्णुर्विष्णुः पर्वतमस्तके ज्वालामालाकुले विष्णुः सर्वं विष्णुमयं जगत् अथ श्री शालिग्राम स्तोत्रम् अस्य श्री शालिग्राम स्तोत्र मंत्रस्य श्री भगवान् ऋषिः नारायणो देवता अनुष्टुप् श्री शालिग्राम स्तोत्र मंत्र जपे विनियोगः। युधिष्ठिर उवाच श्रीदेवदेवदेवेश देवतार्चनमुत्तमं तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तम। श्रीभगवानुवाच गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे दशयोजनविस्तीर्णा महाक्षेत्रवसुन्धरा शालग्रामो भवेद्देवो देवी द्वारावती भवेत् उभयोः संगमो यत्र मुक्तिस्तत्र न संशयः शालिग्रामशिला यत्र यत्र द्वारावती शिला उभयोः संगमो यत्र मुक्तिस्तत्र न संशयः आजन्मकृत पापानां प्रायश्चित्तं य इच्छति शालिग्रामशिलावारि पापहारि नमोस्तुते अकाल मृत्युहरणं सर्वव्याधिविनाशनं विष्णोः पादोदकं पीत्वा शिरसा धारयाम्यहं शङ्खमध्ये स्थितं तोयं भ्रामितं केशवोपरि अङ्गलग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत् स्नानोदकं पिबेन्नित्यं चक्राङ्कितशिलोद्भवं प्रक्षाल्य शुद्धं तत्तोयं ब्रह्महत्यां व्यपोहति अग्निष्टोमसहस्राणि वाजपेयशतानि च सम्यक् फलमवाप्नोति विष्णोर्नैवेद्यभक्षणात् नैवेद्ययुक्तां तुलसीं च मिश्रितां विशेषतः पादजलेन विष्णोः योष्णाति नित्यं पुरतो मुरारेः प्राप्नोति यज्ञायुतकोटिपुण्यम्।
खण्डिताः स्फुटिता भिन्ना वहनि दग्धास्तथैव च शालिग्रामशिला यत्र तत्र दोषो न विद्यते न मन्त्रः पूजनं नैव न तीर्थं न च भावना न स्तुतिर्नोपचारश्च शालिग्रामशिलार्चने ब्रह्महत्यादिकं पापं मनोवाक्काय सम्भवं शीघ्रं नश्यति तत्सर्वं शालिग्रामशिलार्चनात् नानावर्णमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं नारायणोद्भवो देवश्चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम् कृष्णे शिलातले यत्र सूक्ष्मं चक्रं च दृश्यते सौभाग्यं सन्ततिं धत्ते सर्वसौख्यं ददाति च वासुदेवस्य चिह्नानि दृष्ट्वा पापैः प्रमुच्यते श्रीधरः सुकरे वामे हरिद्वर्णस्तु दृश्यते वराहरूपिणं देवं कूर्माङ्गैरपि चिह्नितं गोपदं तत्र दृश्येत वाराहं वामनं तथा पीतवर्णं तु देवानां रक्तवर्णं भयावहं नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितं शङ्खचक्रगदाकूर्माः शङ्खो यत्र प्रदृश्यते शङ्खवर्णस्य देवानां वामे देवस्य लक्षणं दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं पूर्णद्वारेण संकीर्णा पीतरेखा च दृश्यते छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः चिपिटे च महादुःखं शूलाग्रे तूरणं ध्रुवं ललाटे शेषभोगस्तु शिरोपरि शुकाञ्चनं चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणं वामपार्श्वे च वै चक्रे कृष्णवर्णस्तु पिङ्गलं लक्ष्मीनृसिंहदेवानां पृथग्वर्णस्तु दृश्यते लम्बोष्ठे च दरिद्रं स्यात् पिङ्गले हानिरेव च लग्नचक्रे भवेद्व्याधिर्विदारे मरणं ध्रुवं पादोदकं च निर्माल्यं मस्तके धारयेत् सदा विष्णोर्दृष्टं भक्षितव्यं तुलसीदलमिश्रितं कल्पकोटिसहस्राणि वैकुण्ठे वसते सदा शालिग्रामशिलाबिन्दुर्हत्याकोटिविनाशनः तस्मात् सम्पूजयेद्ध्यात्वा पूजितं चापि सर्वदा शालिग्रामशिलास्तोत्रं यः पठेच्च द्विजोत्तमः स गच्छेत् परमं स्थानं यत्र लोकेश्वरो हरिः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति दशावतारो देवानां पृथग्वर्णस्तु दृश्यते ईप्सितं लभते राज्यं विष्णुपूजामनुक्रमात् कोट्यो हि ब्रह्महत्यानाम् अगम्यागम्यकोटयः ताः सर्वा नाशमायान्ति विष्णुनैवेद्यभक्षणात् विष्णोः पादोदकं पीत्वा कोटिजन्माघनाशनं तस्मादष्टगुणं पापं भूमौ बिन्दुनिपातनात् अथ श्रीवराह स्तोत्रम् चिदानन्दघनं शुद्धं विश्वमङ्गलकारकं मोक्षहेतुं हि तं विष्णुं वन्दे वाराहरूपिणं नेति नेति श्रुतिर्ब्रूते यस्य रूपं विनिर्णयन् परब्रह्महितं विष्णुं वन्दे वाराहरूपिणं तत्त्वमसीति वक्तारम् आविर्भूतं जगत्पतिं श्रीसद्गुरुं हितं विष्णुं वन्दे वाराहरूपिणं रसातलगतां भूमिं गजः कमलिनीमिव उद्दधारहि तं विष्णुं वन्दे वाराहरूपिणम् अवधीयो हिरण्याक्षं विश्वकण्टकराक्षसं विश्वपालहितं विष्णुं वन्दे वाराहरूपिणं धर्मोद्धारावतारोऽयं सज्जनावनहेतुकं जगत्पतिं हितं विष्णुं
वन्दे वाराहरूपिणम् अत्यन्तकरुणासान्द्रं जगदुद्धारकं परं भवतारं हि तं विष्णुं वन्दे वाराहरूपिणं सदैवाक्लिष्टकर्माणं जगतस्थितिहेतवे भवनौकां हि तं विष्णुं वन्दे वाराहरूपिणं श्री विष्णुदेवार्पणमस्तु। ॐ विष्णुपञ्जरकं दिव्यं सर्वदुष्टनिवारणम् उग्रतेजो महावीर्यं सर्वशत्रुनिकृन्तनं त्रिपुरं दहमानस्य हरस्य ब्रह्मणोदितं तदहं सम्प्रवक्ष्यामि आत्मरक्षाकरं नृणां पादौ रक्षतु गोविन्दो जङ्घे चैव त्रिविक्रमः ऊरू मे केशवः पातु कटिं चैव जनार्दनः नाभिं चैवाच्युतः पातु गुह्यं चैव तु वामनः उदरं पद्मनाभश्च पृष्ठं चैव तु माधवः वामपार्श्वं तदा विष्णुर्दक्षिणं मधुसूदनः बाहू वै वासुदेवश्च हृदि दामोदरस्तथा कण्ठं रक्षतु वाराहः कृष्णश्च मुखमण्डलं माधवः कर्णमूले तु ऋषिकेशश्च नासिके नेत्रे नारायणो रक्षिल् ललाटं गरुडध्वजः कपोलौ केशवो रक्षित् वैकुण्ठः सर्वतो दिशां श्रीवत्साङ्कश्च सर्वेषाम् अङ्गानां रक्षको भवेत् पूर्वस्यां पुण्डरीकाक्ष आग्नेयां श्रीधरस्तथा दक्षिणे नारसिंहश्च नैररित्यां माधवोऽवतु पुरुषोत्तमो मे वारुण्यां वायव्यां च जनार्दनः गदाधरस्तु कौवीर्याम् ईशान्यां पातु केशवः आकाशे च गदा पातु पाताले च सुदर्शनं सन्नद्धः सर्वगात्रेषु प्रविष्टो विष्णुपञ्जरः विष्णुपञ्जरविष्टोऽहं विचरामि महीतले राजद्वारे पथे घोरे संग्रामे शत्रुसङ्कटे नदीषु च रणे चैव चोरव्याघ्रभयेषु च डाकिनी प्रेतभूतेषु भयं तस्य न जायते रक्ष रक्ष महादेव रक्ष रक्ष जनेश्वर रक्षन्तु देवताः सर्वा ब्रह्म विष्णु महेश्वराः जले रक्षतु वाराहः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः दिवा रक्षतु मां सूर्यो रात्रौ रक्षतु चन्द्रमाः पन्थानं दुर्गमं रक्षेत् सर्वमेव जनार्दनः रोगविघ्नहतश्चैव ब्रह्मः गुरुतल्पगः स्त्रीहन्ता बालघाती च सुरापो वृषलीपतिः मुच्यते सर्वपापेभ्यो यः पठेन्नात्र संशयः अपुत्रो लभते पुत्रं धनार्थी लभते धनं विद्यार्थी लभते विद्यां मोक्षार्थी लभते गतिम् आपदो हरते नित्यं विष्णुस्तोत्रार्थसम्पदा यस्त्विदं पठते स्तोत्रं विष्णुपञ्जरमुत्तमं मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति गोसहस्रफलं तस्य वाजपेयशतस्य च अश्वमेधसहस्रस्य फलं प्राप्नोति मानवः सर्वकामं लभेदस्य पठनान्नात्र संशयः जले विष्णुः स्थले विष्णुः पर्वतमस्तके ज्वालामालाकुले विष्णुः सर्वं विष्णुमयं जगत्। अथ श्री शालिग्राम स्तोत्रम्। अस्य श्री शालिग्राम स्तोत्र मंत्रस्य श्री भगवान् ऋषिः नारायणो देवता अनुष्टोप्छन्दः श्री शालिग्राम स्तोत्र मंत्र जपे विनियोगः। युधिष्ठिर उवाच श्रीदेव देव देवेश देवतार्चनमुत्तमं तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तम। श्रीभगवानुवाच
गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे 10 योजन विस्तीर्णा महाक्षेत्रवसुन्धरा शालग्रामो भवेद्देवो देवी द्वारावती भवेत् उभयोः सङ्गमो यत्र मुक्तिस्तत्र न संशयः शालिग्रामशिला यत्र यत्र द्वारावती शिला उभयोः सङ्गमो यत्र मुक्तिस्तत्र न संशयः आजन्मकृतपापानां प्रायश्चित्तं य इच्छति शालिग्रामशिलावारि पापहारि नमोऽस्तुते अकालमृत्युहरणं सर्वव्याधिविनाशनं विष्णोः पादोदकं पीत्वा शिरसा धारयाम्यहं शङ्खमध्ये स्थितं तोयं भ्रामितं केशवोपरि अङ्गलग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत् स्नानोदकं पिबेन्नित्यं चक्राङ्कितशिलोद्भवं प्रक्षाल्य शुद्धं तत्तोयं ब्रह्महत्यां व्यपोहति अग्निष्टोमसहस्राणि वाजपेयशतानि च सम्यक् फलमवाप्नोति विष्णोर्नैवेद्यभक्षणात् नैवेद्ययुक्तां तुलसीं च मिश्रितां विशेषतः पादजलेन विष्णोः योष्णाति नित्यं पुरतो मुरारेः प्राप्नोति यज्ञायुतकोटिपुण्यम् खण्डिताः स्फुटिता भिन्ना वह्निदग्धास्तथैव च शालिग्रामशिला यत्र तत्र दोषो न विद्यते न मन्त्रः पूजनं नैव न तीर्थं न च भावना न स्तुतिर्नोपचारश्च शालिग्रामशिलार्चने ब्रह्महत्यादिकं पापं मनोवाक्कायसम्भवं शीघ्रं नश्यति तत्सर्वं शालिग्रामशिलार्चनात् नानावर्णमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं नारायणोद्भवो देवश्चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं कृष्णे शिलातले यत्र सूक्ष्मं चक्रं च दृश्यते सौभाग्यं सन्ततिं धत्ते सर्वसौख्यं ददाति च वासुदेवस्य चिह्नानि दृष्ट्वा पापैः प्रमुच्यते श्रीधरः सुकरे वामे हरिद्वर्णस्तु दृश्यते वराहरूपिणं देवं कूर्माङ्गैरपि चिह्नितं गोपदं तत्र दृश्येत वाराहं वामनं तथा पीतवर्णं तु देवानां रक्तवर्णं भयावहं नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितं शङ्खचक्रगदाकूर्माः शङ्खो यत्र प्रदृश्यते शङ्खवर्णस्य देवानां वामे देवस्य लक्षणं दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं पूर्णद्वारेण संकीर्णा पीतरेखा च दृश्यते छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः चिपिते च महादुःखं शूलाग्रे तूरणं ध्रुवं ललाटे शेषभोगस्तु शिरोपरि शुकाञ्चनं चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणं वामपार्श्वे च वैचक्रे कृष्णवर्णस्तु पिङ्गलं लक्ष्मीनृसिंहदेवानां पृथग्वर्णस्तु दृश्यते लम्बोष्ठे च दरिद्रं स्यात् पिङ्गले हानिरेव च लग्नचक्रे भवेद्व्याधिर्विदारे मरणं ध्रुवं पादोदकं च निर्माल्यं मस्तके धारयेत् सदा विष्णोर्दृष्टं भक्षितव्यं तुलसीदलमिश्रितं कल्पकोटिसहस्राणि वैकुण्ठे वसते सदा शालिग्रामशिलाबिन्दुर् हत्याकोटिविनाशनः तस्मात् सम्पूजयेद्ध्यात्वा पूजितं चापि सर्वदा शालिग्रामशिलास्तोत्रं यः पठेच्च द्विजोत्तमः स गच्छेत् परमं स्थानं यत्र लोकेश्वरो हरिः
सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति। दशावतारो देवानां पृथग्वर्णस्तु दृश्यते। ईप्सितं लभते राज्यं विष्णुपूजामनुक्रमात्। कोट्यो हि ब्रह्महत्यानाम् अगम्यागम्यकोटयः। ताः सर्वा नाशमायान्ति विष्णुनैवेद्यभक्षणात्। विष्णोः पादोदकं पीत्वा कोटिजन्माघनाशनं। तस्मादष्टगुणं पापं भूमौ बिन्दुनिपातनात्। अथ श्री वराह स्तोत्रम्। चिदानन्दघनं शुद्धं विश्वमङ्गलकारकं मोक्षहेतुं हि तं विष्णुं वन्दे वाराहरूपिणं। नेति नेति श्रुतिर्ब्रूते यस्य रूपं विनिर्णयन् परब्रह्महितं विष्णुं वन्दे वाराहरूपिणं। तत्त्वमसीति वक्तारम् आविर्भूतं जगत्पतिं श्रीसद्गुरुं हितं विष्णुं वन्दे वाराहरूपिणं। रसातलगतां भूमिं गजः कमलिनीमिव उद्दधारहि तं विष्णुं वन्दे वाराहरूपिणम्। अवधीयो हिरण्याक्षं विश्वकण्टकराक्षसं विश्वपालहितं विष्णुं वन्दे वाराहरूपिणम्। धर्मोद्धारावतारोऽयं सज्जनावनहेतुकं जगत्पतिं हितं विष्णुं वन्दे वाराहरूपिणम्। अत्यन्तकरुणासान्द्रं जगदुद्धारकं परं भवतारं हि तं विष्णुं वन्दे वाराहरूपिणम्। सदैवाक्लिष्टकर्माणं जगतस्थितिहेतवे भवनौकां हि तं विष्णुं वन्दे वाराहरूपिणम्। श्री विष्णुदेवार्पणमस्तु। ॐ विष्णुपञ्जरकं दिव्यं सर्वदुष्टनिवारणम् उग्रतेजो महावीर्यं सर्वशत्रुनिकृन्तनं त्रिपुरं दहमानस्य हरस्य ब्रह्मणोदितं तदहं सम्प्रवक्ष्यामि। आत्मरक्षाकरं नृणां पादौ रक्षतु गोविन्दो जङ्घे चैव त्रिविक्रमः। ऊरू मे केशवः पातु कटिं चैव जनार्दनः। नाभिं चैवाच्युतः पातु गुह्यं चैव तु वामनः। उदरं पद्मनाभश्च पृष्ठं चैव तु माधवः। वामपार्श्वं तदा विष्णुर्दक्षिणं मधुसूदनः। बाहू वै वासुदेवश्च हृदि दामोदरस्तथा। कण्ठं रक्षतु वाराहः कृष्णश्च मुखमण्डलं। माधवः कर्णमूले तु ऋषिकेशश्च नासिके। नेत्रे नारायणो रक्षिल् ललाटं गरुडध्वजः। कपोलौ केशवो रक्षित् वैकुण्ठः सर्वतो दिशां। श्रीवत्साङ्कश्च सर्वेषाम् अङ्गानां रक्षको भवेत्। पूर्वस्यां पुण्डरीकाक्ष आग्नेयां श्रीधरस्तथा। दक्षिणे नारसिंहश्च नैररित्यां माधवोऽवतु। पुरुषोत्तमो मे वारुण्यां वायव्यां च जनार्दनः। गदाधरस्तु कौवेर्याम् ईशान्यां पातु केशवः। आकाशे च गदा पातु पाताले च सुदर्शनं। सन्नद्धः सर्वगात्रेषु प्रविष्टो विष्णुपञ्जरः। विष्णुपञ्जरविष्टोऽहं विचरामि महीतले। राजद्वारे पथे घोरे संग्रामे शत्रुसङ्कटे। नदीषु च रणे चैव चोरव्याघ्रभयेषु च। डाकिनी प्रेतभूतेषु भयं तस्य न जायते। रक्ष रक्ष महादेव रक्ष रक्ष जनेश्वर। रक्षन्तु देवताः सर्वा ब्रह्म विष्णु महेश्वराः। जले रक्षतु वाराहः स्थले रक्षतु वामनः। अटव्यां नारसिंहश्च सर्वतः पातु केशवः। दिवा रक्षतु मां सूर्यो रात्रौ रक्षतु चन्द्रमा।
पन्थानं दुर्गमं रक्षेत् सर्वमेव जनार्दनः। रोगविघ्नहतश्चैव ब्रह्मः गुरुतल्पगः। स्त्रीहन्ता बालघाती च शूरापो वृषलीपतिः। मुच्यते सर्वपापेभ्यो यः पठेन्नात्र संशयः। अपुत्रो लभते पुत्रं धनार्थी लभते धनं। विद्यार्थी लभते विद्यां मोक्षार्थी लभते गतिम्। आपदो हरते नित्यं विष्णुस्तोत्रार्थसम्पदा। यस्त्विदं पठते स्तोत्रं विष्णुपञ्जरमुत्तमं। मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति। गोसहस्रफलं तस्य वाजपेयशतस्य च अश्वमेधसहस्रस्य फलं प्राप्नोति मानवः। सर्वकामं लभेदस्य पठनान्नात्र संशयः। जले विष्णुः स्थले विष्णुर्विष्णुः पर्वतमस्तके। ज्वालामालाकुले विष्णुः सर्वं विष्णुमयं जगत्। अथ श्री शालिग्राम स्तोत्रम्। अस्य श्री शालिग्राम स्तोत्र मंत्रस्य श्री भगवान् ऋषिः नारायणो देवता अनुष्टुप् छन्दः। श्री शालिग्राम स्तोत्र मंत्र जपे विनियोगः। युधिष्ठिर उवाच श्रीदेव देव देवेश देवतार्चनमुत्तमं तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तम। श्रीभगवानुवाच गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे 10 योजन विस्तीर्णा महाक्षेत्रवसुन्धरा। शालग्रामो भवेद्देवो देवी द्वारावती भवेत्। उभयोः संगमो यत्र मुक्तिस्तत्र न संशयः। शालिग्रामशिला यत्र यत्र द्वारावती शिला। उभयोः संगमो यत्र मुक्तिस्तत्र न संशयः। आजन्मकृत पापानां प्रायश्चित्तं य इच्छति। शालिग्रामशिलावारि पापहारि नमोस्तुते। अकालमृत्युहरणं सर्वव्याधिविनाशनं विष्णोः पादोदकं पीत्वा शिरसा धारयाम्यहम्। शङ्खमध्ये स्थितं तोयं भ्रामितं केशवोपरि। अङ्गलग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत्। स्नानोदकं पिबेन्नित्यं चक्राङ्कितशिलोद्भवं। प्रक्षाल्य शुद्धं तत्तोयं ब्रह्महत्यां व्यपोहति। अग्निष्टोम सहस्राणि वाजपेयशतानि च सम्यक् फलमवाप्नोति विष्णोर्नैवेद्यभक्षणात्। नैवेद्ययुक्तां तुलसीं च मिश्रितां विशेषतः पादजलेन विष्णोः योष्णाति नित्यं पुरतो मुरारेः। प्राप्नोति यज्ञायुतकोटिपुण्यम्। खण्डिताः स्फुटिता भिन्ना वहनि दग्धास्तथैव च। शालिग्रामशिला यत्र तत्र दोषो न विद्यते। न मन्त्रः पूजनं नैव न तीर्थं न च भावना न स्तुतिर्नोपचारश्च। शालिग्रामशिलार्चने ब्रह्महत्यादिकं पापं मनोवाक्काय सम्भवं। शीघ्रं नश्यति तत्सर्वं शालिग्रामशिलार्चनात्। नानावर्णमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम्। नारायणोद्भवो देवश्चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम्। कृष्णे शिलातले यत्र सूक्ष्मं चक्रं च दृश्यते। सौभाग्यं सन्ततिं धत्ते सर्वसौख्यं ददाति च। वासुदेवस्य चिह्नानि दृष्ट्वा पापैः प्रमुच्यते। श्रीधरः सुकरे वामे हरिद्वर्णस्तु दृश्यते। वराहरूपिणं देवं कूर्माङ्गैरपि चिह्नितं। गोपदं तत्र दृश्येत वाराहं वामनं तथा। पीतवर्णं तु देवानां रक्तवर्णं भयावहं। नारसिंहो भवेद्देवो
मोक्षदं च प्रकीर्तितं शङ्खचक्रगदाकूर्मः शङ्खो यत्र प्रदृश्यते शङ्खवर्णस्य देवानां वामे देवस्य लक्षणं दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं पूर्णद्वारेण संकीर्णा पीतरेखा च दृश्यते छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः चिपिटे च महादुःखं शूलाग्रे तूरणं ध्रुवं ललाटे शेषभोगस्तु शिरोपरि शुकाञ्चनं चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणं वामपार्श्वे च वैचक्रे कृष्णवर्णस्तु पिङ्गलं लक्ष्मीनृसिंहदेवानां पृथग्वर्णस्तु दृश्यते लम्बोष्ठे च दरिद्रं स्यात् पिङ्गले हानिरेव च लग्नचक्रे भवेद्व्याधिर्विदारे मरणं ध्रुवं पादोदकं च निर्माल्यं मस्तके धारयेत् सदा विष्णोर्दृष्टं भक्षितव्यं तुलसीदलमिश्रितं कल्पकोटिसहस्राणि वैकुण्ठे वसते सदा शालिग्रामशिलाबिन्दुर्हत्याकोटिविनाशनः तस्मात् सम्पूजयेद्ध्यात्वा पूजितं चापि सर्वदा शालिग्रामशिलास्तोत्रं यः पठेच्च द्विजोत्तमः स गच्छेत् परमं स्थानं यत्र लोकेश्वरो हरिः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति दशावतारो देवानां पृथग्वर्णस्तु दृश्यते ईप्सितं लभते राज्यं विष्णुपूजामनुक्रमात् कोट्यो हि ब्रह्महत्यानाम् अगम्यागम्यकोटयः ताः सर्वा नाशमायान्ति विष्णुनैवेद्यभक्षणात् विष्णोः पादोदकं पीत्वा कोटिजन्माघनाशनं तस्मादष्टगुणं पापं भूमौ बिन्दुनिपातनात् अथ श्रीवराह स्तोत्रम् चिदानन्दघनं शुद्धं विश्वमङ्गलकारकं मोक्षहेतुं हि तं विष्णुं वन्दे वाराहरूपिणं नेति नेति श्रुतिर्ब्रूते यस्य रूपं विनिर्णयन् परब्रह्महितं विष्णुं वन्दे वाराहरूपिणं तत्त्वमसीति वक्तारम् आविर्भूतं जगत्पतिं श्रीसद्गुरुं हितं विष्णुं वन्दे वाराहरूपिणं रसातलगतां भूमिं गजः कमलिनीमिव उद्दधारहि तं विष्णुं वन्दे वाराहरूपिणम् अवधीयो हिरण्याक्षं विश्वकण्टकराक्षसं विश्वपालहितं विष्णुं वन्दे वाराहरूपिणं धर्मोद्धारावतारोऽयं सज्जनावनहेतुकं जगत्पतिं हितं विष्णुं वन्दे वाराहरूपिणम् अत्यन्तकरुणासान्द्रं जगदुद्धारकं परं भवतारं हि तं विष्णुं वन्दे वाराहरूपिणं सदैवाक्लिष्टकर्माणं जगतस्थितिहेतवे भवनौकां हि तं विष्णुं वन्दे वाराहरूपिणं श्रीविष्णुदेवार्पणमस्तु। ॐ विष्णुपञ्जरकं दिव्यं सर्वदुष्टनिवारणम् उग्रतेजो महावीर्यं सर्वशत्रुनिकृन्तनं त्रिपुरं दहमानस्य हरस्य ब्रह्मणोदितं तदहं सम्प्रवक्ष्यामि आत्मरक्षाकरं नृणां पादौ रक्षतु गोविन्दो जङ्घे चैव त्रिविक्रमः ऊरू मे केशवः पातु कटिं चैव जनार्दनः नाभिं चैवाच्युतः पातु गुह्यं चैव तु वामनः उदरं पद्मनाभश्च पृष्ठं चैव तु माधवः वामपार्श्वं तदा विष्णुर्दक्षिणं मधुसूदनः बाहू वै वासुदेवश्च हृदि दामोदरस्तथा कण्ठं रक्षतु वाराहः कृष्णश्च मुखमण्डलं माधवः कर्णमूले तु ऋषिकेशश्च नासिके नेत्रे नारायणो रक्षिल् ललाटं गरुडध्वजः
कपोलौ केशवो रक्षित वैकुण्ठः सर्वतो दिशां श्रीवत्साङ्कश्च सर्वेषाम् अङ्गानां रक्षको भवेत् पूर्वस्यां पुण्डरीकाक्ष आग्नेयां श्रीधरस्तथा दक्षिणे नारसिंहश्च नैररित्यां माधवोऽवतु पुरुषोत्तमो मे वारुण्यां वायव्यां च जनार्दनः गदाधरस्तु कौवीर्याम् ईशान्यां पातु केशवः आकाशे च गदा पातु पाताले च सुदर्शनम् सन्नद्धः सर्वगात्रेषु प्रविष्टो विष्णुपञ्जरः विष्णुपञ्जरविष्टोऽहं विचरामि महीतले राजद्वारे पथे घोरे संग्रामे शत्रुसङ्कटे नदीषु च रणे चैव चोरव्याघ्रभयेषु च डाकिनी प्रेतभूतेषु भयं तस्य न जायते रक्ष रक्ष महादेव रक्ष रक्ष जनेश्वर रक्षन्तु देवताः सर्वा ब्रह्म विष्णु महेश्वराः जले रक्षतु वाराहः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः दिवा रक्षतु मां सूर्यो रात्रौ रक्षतु चन्द्रमाः पन्थानं दुर्गमं रक्षेत् सर्वमेव जनार्दनः रोगविघ्नहतश्चैव ब्रह्मः गुरुतल्पगः स्त्रीहन्ता बालघाती च शूरापो वृषलीपतिः मुच्यते सर्वपापेभ्यो यः पठेन्नात्र संशयः अपुत्रो लभते पुत्रं धनार्थी लभते धनं विद्यार्थी लभते विद्यां मोक्षार्थी लभते गतिम् आपदो हरते नित्यं विष्णुस्तोत्रार्थसम्पदा यस्त्विदं पठते स्तोत्रं विष्णुपञ्जरमुत्तमं मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति गोसहस्रफलं तस्य वाजपेयशतस्य च अश्वमेधसहस्रस्य फलं प्राप्नोति मानवः सर्वकामं लभेदस्य पठनान्नात्र संशयः जले विष्णुः स्थले विष्णुः पर्वतमस्तके ज्वालामालाकुले विष्णुः सर्वं विष्णुमयं जगत् अथ श्री शालिग्राम स्तोत्रम् अस्य श्री शालिग्राम स्तोत्र मंत्रस्य श्री भगवान् ऋषिः नारायणो देवता अनुष्टुप् श्री शालिग्राम स्तोत्र मंत्र जपे विनियोगः। युधिष्ठिर उवाच श्रीदेवदेवदेवेश देवतार्चनमुत्तमं तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तम। श्रीभगवानुवाच गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे 10 योजन विस्तीर्णा महाक्षेत्रवसुन्धरा शालग्रामो भवेद्देवो देवी द्वारावती भवेत् उभयोः संगमो यत्र मुक्तिस्तत्र न संशयः शालिग्रामशिला यत्र द्वारावती शिला उभयोः संगमो यत्र मुक्तिस्तत्र न संशयः आजन्मकृत पापानां प्रायश्चित्तं य इच्छति शालिग्रामशिलावारि पापहारि नमोस्तुते अकालमृत्युहरणं सर्वव्याधिविनाशनं विष्णोः पादोदकं पीत्वा शिरसा धारयाम्यहं शङ्खमध्ये स्थितं तोयं भ्रामितं केशवोपरि अङ्गलग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत् स्नानोदकं पिबेन्नित्यं चक्राङ्कितशिलोद्भवं प्रक्षाल्य शुद्धं तत्तोयं ब्रह्महत्यां व्यपोहति अग्निष्टोमसहस्राणि वाजपेयशतानि च सम्यक् फलमवाप्नोति विष्णोर्नैवेद्यभक्षणात् नैवेद्ययुक्तां तुलसीं च मिश्रितां विशेषतः पादजलेन विष्णोः योष्णाति नित्यं पुरतो मुरारेः प्राप्नोति यज्ञायुतकोटिपुण्यम्
खण्डिताः स्फुटिता भिन्ना वह्निदग्धास्तथैव च शालिग्रामशिला यत्र तत्र दोषो न विद्यते न मन्त्रः पूजनं नैव न तीर्थं न च भावना न स्तुतिर्नोपचारश्च शालिग्रामशिलार्चने ब्रह्महत्यादिकं पापं मनोवाक्कायसम्भवं शीघ्रं नश्यति तत्सर्वं शालिग्रामशिलार्चनात् नानावर्णमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं नारायणोद्भवो देवश्चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम् कृष्णे शिलातले यत्र सूक्ष्मं चक्रं च दृश्यते सौभाग्यं सन्ततिं धत्ते सर्वसौख्यं ददाति च वासुदेवस्य चिह्नानि दृष्ट्वा पापैः प्रमुच्यते श्रीधरः सुकरे वामे हरिद्वर्णस्तु दृश्यते वराहरूपिणं देवं कूर्माङ्गैरपि चिह्नितं गोपदं तत्र दृश्येत वाराहं वामनं तथा पीतवर्णं तु देवानां रक्तवर्णं भयावहं नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितं शङ्खचक्रगदाकूर्मः शङ्खो यत्र प्रदृश्यते शङ्खवर्णस्य देवानां वामे देवस्य लक्षणं दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं पूर्णद्वारेण संकीर्णा पीतरेखा च दृश्यते छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः चिपिटे च महादुःखं शूलाग्रे तूरणं ध्रुवं ललाटे शेषभोगस्तु शिरोपरि शुकाञ्चनं चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणं वामपार्श्वे च वैचक्रे कृष्णवर्णस्तु पिङ्गलं लक्ष्मीनृसिंहदेवानां पृथग्वर्णस्तु दृश्यते लम्बोष्ठे च दरिद्रं स्यात् पिङ्गले हानिरेव च लग्नचक्रे भवेद्व्याधिर्विदारे मरणं ध्रुवं पादोदकं च निर्माल्यं मस्तके धारयेत् सदा विष्णोर्दृष्टं भक्षितव्यं तुलसीदलमिश्रितं कल्पकोटिसहस्राणि वैकुण्ठे वसते सदा शालिग्रामशिलाबिन्दुर्हत्याकोटिविनाशनः तस्मात् सम्पूजयेद्ध्यात्वा पूजितं चापि सर्वदा शालिग्रामशिलास्तोत्रं यः पठेच्च द्विजोत्तमः स गच्छेत् परमं स्थानं यत्र लोकेश्वरो हरिः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति दशावतारो देवानां पृथग्वर्णस्तु दृश्यते ईप्सितं लभते राज्यं विष्णुपूजामनुक्रमात् कोट्यो हि ब्रह्महत्यानाम् अगम्यागम्यकोटयः ताः सर्वा नाशमायान्ति विष्णुनैवेद्यभक्षणात् विष्णोः पादोदकं पीत्वा कोटिजन्माघनाशनं तस्मादष्टगुणं पापं भूमौ बिन्दुनिपातनात् अथ श्रीवराह स्तोत्रम् चिदानन्दघनं शुद्धं विश्वमङ्गलकारकं मोक्षहेतुं हि तं विष्णुं वन्दे वाराहरूपिणं नेति नेति श्रुतिर्ब्रूते यस्य रूपं विनिर्णयन् परब्रह्महितं विष्णुं वन्दे वाराहरूपिणं तत्त्वमसीति वक्तारम् आविर्भूतं जगत्पतिं श्रीसद्गुरुं हितं विष्णुं वन्दे वाराहरूपिणं रसातलगतां भूमिं गजः कमलिनीमिव उद्दधारहि तं विष्णुं वन्दे वाराहरूपिणम् अवधीयो हिरण्याक्षं विश्वकण्टकराक्षसं विश्वपालहितं विष्णुं वन्दे वाराहरूपिणं धर्मोद्धारावतारोऽयं सज्जनावनहेतुकं जगत्पतिं हितं विष्णुं वन्दे वाराहरूपिणम् अत्यन्तकरुणासान्द्रं जगदुद्धार
संहारकं परं भवतारं हि तं विष्णुं वन्दे वाराहरूपिणं सदैवाक्लिष्टकर्माणं जगतस्थितिहेतवे भवनौकां हि तं विष्णुं वन्दे वाराहरूपिणं श्री विष्णुदेवार्पणमस्तु। ॐ विष्णुपञ्जरकं दिव्यं सर्वदुष्टनिवारणम् उग्रतेजो महावीर्यं सर्वशत्रुनिकृन्तनं त्रिपुरं दहमानस्य हरस्य ब्रह्मणोदितं तदहं सम्प्रवक्ष्यामि आत्मरक्षाकरं नृणां पादौ रक्षतु गोविन्दो जङ्घे चैव त्रिविक्रमः ऊरू मे केशवः पातु कटिं चैव जनार्दनः नाभिं चैवाच्युतः पातु गुह्यं चैव तु वामनः उदरं पद्मनाभश्च पृष्ठं चैव तु माधवः वामपार्श्वं तदा विष्णुर्दक्षिणं मधुसूदनः बाहू वै वासुदेवश्च हृदि दामोदरस्तथा कण्ठं रक्षतु वाराहः कृष्णश्च मुखमण्डलं माधवः कर्णमूले तु ऋषिकेशश्च नासिके नेत्रे नारायणो रक्षिल् ललाटं गरुडध्वजः कपोलौ केशवो रक्षित् वैकुण्ठः सर्वतो दिशां श्रीवत्साङ्कश्च सर्वेषाम् अङ्गानां रक्षको भवेत् पूर्वस्यां पुण्डरीकाक्ष आग्नेयां श्रीधरस्तथा दक्षिणे नारसिंहश्च नैररित्यां माधवो वतु पुरुषोत्तमो मे वारुण्यां वायव्यां च जनार्दनः गदाधरस्तु कौवेर्याम् ईशान्यां पातु केशवः आकाशे च गदा पातु पाताले च सुदर्शनं सन्नद्धः सर्वगात्रेषु प्रविष्टो विष्णुपञ्जरः विष्णुपञ्जरविष्टोऽहं विचरामि महीतले राजद्वारे पथे घोरे संग्रामे शत्रुसङ्कटे नदीषु च रणे चैव चोरव्याघ्रभयेषु च डाकिनी प्रेतभूतेषु भयं तस्य न जायते रक्ष रक्ष महादेव रक्ष रक्ष जनेश्वर रक्षन्तु देवताः सर्वा ब्रह्म विष्णु महेश्वराः जले रक्षतु वाराहः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः दिवा रक्षतु मां सूर्यो रात्रौ रक्षतु चन्द्रमाः पन्थानं दुर्गमं रक्षेत् सर्वमेव जनार्दनः रोगविघ्नहतश्चैव ब्रह्मः गुरुतल्पगः स्त्रीहन्ता बालघाती च सुरापो वृषलीपतिः मुच्यते सर्वपापेभ्यो यः पठेन्नात्र संशयः अपुत्रो लभते पुत्रं धनार्थी लभते धनं विद्यार्थी लभते विद्यां मोक्षार्थी लभते गतिम् आपदो हरते नित्यं विष्णुस्तोत्रार्थसम्पदा यस्त्विदं पठते स्तोत्रं विष्णुपञ्जरमुत्तमं मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति गोसहस्रफलं तस्य वाजपेयशतस्य च अश्वमेधसहस्रस्य फलं प्राप्नोति मानवः सर्वकामं लभेदस्य पठनान्नात्र संशयः जले विष्णुः स्थले विष्णुः पर्वतमस्तके ज्वालामालाकुले विष्णुः सर्वं विष्णुमयं जगत् अथ श्री शालिग्राम स्तोत्रम् अस्य श्री शालिग्राम स्तोत्र मंत्रस्य श्री भगवान् ऋषिः नारायणो देवता अनुष्टुप् श्री शालिग्राम स्तोत्र मंत्र जपे विनियोगः। युधिष्ठिर उवाच श्रीदेव देव देवेश देवतार्चनमुत्तमं तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तम। श्रीभगवानुवाच गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे
10 योजन विस्तीर्णा महाक्षेत्रवसुन्धरा शालग्रामो भवेद्देवो देवी द्वारावती भवेत् उभयोः संगमो यत्र मुक्तिस्तत्र न संशयः शालिग्रामशिला यत्र यत्र द्वारावती शिला उभयोः संगमो यत्र मुक्तिस्तत्र न संशयः आजन्मकृत पापानां प्रायश्चित्तं य इच्छति शालिग्रामशिलावारि पापहारि नमोस्तुते अकाल मृत्युहरणं सर्वव्याधिविनाशनं विष्णोः पादोदकं पीत्वा शिरसा धारयाम्यहं शङ्खमध्ये स्थितं तोयं भ्रामितं केशवोपरि अङ्गलग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत् स्नानोदकं पिबेन्नित्यं चक्राङ्कितशिलोद्भवं प्रक्षाल्य शुद्धं तत्तोयं ब्रह्महत्यां व्यपोहति अग्निष्टोमसहस्राणि वाजपेयशतानि च सम्यक् फलमवाप्नोति विष्णोर्नैवेद्यभक्षणात् नैवेद्ययुक्तां तुलसीं च मिश्रितां विशेषतः पादजलेन विष्णोः योष्णाति नित्यं पुरतो मुरारेः प्राप्नोति यज्ञायुतकोटिपुण्यम् खण्डिताः स्फुटिता भिन्ना वह्निदग्धास्तथैव च शालिग्रामशिला यत्र तत्र दोषो न विद्यते न मन्त्रः पूजनं नैव न तीर्थं न च भावना न स्तुतिर्नोपचारश्च शालिग्रामशिलार्चने ब्रह्महत्यादिकं पापं मनोवाक्काय सम्भवं शीघ्रं नश्यति तत्सर्वं शालिग्रामशिलार्चनात् नानावर्णमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं नारायणोद्भवो देवश्चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम् कृष्णे शिलातले यत्र सूक्ष्मं चक्रं च दृश्यते सौभाग्यं सन्ततिं धत्ते सर्वसौख्यं ददाति च वासुदेवस्य चिह्नानि दृष्ट्वा पापैः प्रमुच्यते श्रीधरः सुकरे वामे हरिद्वर्णस्तु दृश्यते वराहरूपिणं देवं कूर्माङ्गैरपि चिह्नितं गोपदं तत्र दृश्येत वाराहं वामनं तथा पीतवर्णं तु देवानां रक्तवर्णं भयावहं नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितं शङ्खचक्रगदाकूर्माः शङ्खो यत्र प्रदृश्यते शङ्खवर्णस्य देवानां वामे देवस्य लक्षणं दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं पूर्णद्वारेण संकीर्णा पीतरेखा च दृश्यते छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः चिपिटे च महादुःखं शूलाग्रे तूरणं ध्रुवं ललाटे शेषभोगस्तु शिरोपरि शुकाञ्चनं चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणं वामपार्श्वे च वैचक्रे कृष्णवर्णस्तु पिङ्गलं लक्ष्मीनृसिंहदेवानां पृथग्वर्णस्तु दृश्यते लम्बोष्ठे च दरिद्रं स्यात् पिङ्गले हानिरेव च लग्नचक्रे भवेद्व्याधिर्विदारे मरणं ध्रुवं पादोदकं च निर्माल्यं मस्तके धारयेत् सदा विष्णोर्दृष्टं भक्षितव्यं तुलसीदलमिश्रितं कल्पकोटिसहस्राणि वैकुण्ठे वसते सदा शालिग्रामशिलाबिन्दुर्हत्याकोटिविनाशनः तस्मात् सम्पूजयेद्ध्यात्वा पूजितं चापि सर्वदा शालिग्रामशिलास्तोत्रं यः पठेच्च द्विजोत्तमः स गच्छेत् परमं स्थानं यत्र लोकेश्वरो हरिः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति दशावतारो देवानां पृथग्वर्णस्तु दृश्यते ईप्सितं लभते राज्यं विष्णुपूजामनुक्रमात् कोट्यो हि ब्रह्महत्यानाम् अगम्यागम्यकोटयः
ताः सर्वा नाशमायान्ति विष्णुनैवेद्यभक्षणात्। विष्णोः पादोदकं पीत्वा कोटिजन्माघनाशनं। तस्मादष्टगुणं पापं भूमौ बिन्दुनिपातनात्। अथ श्री वराह स्तोत्रम्। चिदानन्दघनं शुद्धं विश्वमङ्गलकारकं मोक्षहेतुं हि तं विष्णुं वन्दे वाराहरूपिणं। नेति नेति श्रुतिर्ब्रूते यस्य रूपं विनिर्णयन् परब्रह्महितं विष्णुं वन्दे वाराहरूपिणं। तत्त्वमसीति वक्तारम् आविर्भूतं जगत्पतिं श्रीसद्गुरुं हितं विष्णुं वन्दे वाराहरूपिणं। रसातलगतां भूमिं गजः कमलिनीमिव उद्दधारहि तं विष्णुं वन्दे वाराहरूपिणम्। अवधीयो हिरण्याक्षं विश्वकण्टकराक्षसं विश्वपालहितं विष्णुं वन्दे वाराहरूपिणम्। धर्मोद्धारावतारोऽयं सज्जनावनहेतुकं जगत्पतिं हितं विष्णुं वन्दे वाराहरूपिणम्। अत्यन्तकरुणासान्द्रं जगदुद्धारकं परं भवतारं हितं विष्णुं वन्दे वाराहरूपिणम्। सदैवाक्लिष्टकर्माणं जगतस्थितिहेतवे भवनौकां हितं विष्णुं वन्दे वाराहरूपिणम्। श्री विष्णुदेवार्पणमस्तु। ॐ विष्णुपञ्जरकं दिव्यं सर्वदुष्टनिवारणम् उग्रतेजो महावीर्यं सर्वशत्रुनिकृन्तनं त्रिपुरं दहमानस्य हरस्य ब्रह्मणोदितं तदहं सम्प्रवक्ष्यामि। आत्मरक्षाकरं नृणां पादौ रक्षतु गोविन्दो जङ्घे चैव त्रिविक्रमः। ऊरू मे केशवः पातु कटिं चैव जनार्दनः। नाभिं चैवाच्युतः पातु गुह्यं चैव तु वामनः। उदरं पद्मनाभश्च पृष्ठं चैव तु माधवः। वामपार्श्वं तदा विष्णुर्दक्षिणं मधुसूदनः। बाहू वै वासुदेवश्च हृदि दामोदरस्तथा। कण्ठं रक्षतु वाराहः कृष्णश्च मुखमण्डलं। माधवः कर्णमूले तु ऋषिकेशश्च नासिके। नेत्रे नारायणो रक्षिल् ललाटं गरुडध्वजः। कपोलौ केशवो रक्षित् वैकुण्ठः सर्वतो दिशां। श्रीवत्साङ्कश्च सर्वेषाम् अङ्गानां रक्षको भवेत्। पूर्वस्यां पुण्डरीकाक्ष आग्नेयां श्रीधरस्तथा। दक्षिणे नारसिंहश्च नैररित्यां माधवोऽवतु। पुरुषोत्तमो मे वारुण्यां वायव्यां च जनार्दनः। गदाधरस्तु कौवेर्याम् ईशान्यां पातु केशवः। आकाशे च गदा पातु पाताले च सुदर्शनं। सन्नद्धः सर्वगात्रेषु प्रविष्टो विष्णुपञ्जरः। विष्णुपञ्जरविष्टोऽहं विचरामि महीतले। राजद्वारे पथे घोरे सङ्ग्रामे शत्रुसङ्कटे। नदीषु च रणे चैव चोरव्याघ्रभयेषु च। डाकिनी प्रेतभूतेषु भयं तस्य न जायते। रक्ष रक्ष महादेव रक्ष रक्ष जनेश्वर। रक्षन्तु देवताः सर्वा ब्रह्म विष्णु महेश्वराः। जले रक्षतु वाराहः स्थले रक्षतु वामनः। अटव्यां नारसिंहश्च सर्वतः पातु केशवः। दिवा रक्षतु मां सूर्यो रात्रौ रक्षतु चन्द्रमाः। पन्थानं दुर्गमं रक्षेत् सर्वमेव जनार्दनः। रोगविघ्नहतश्चैव ब्रह्मः गुरुतल्पगः। स्त्रीहन्ता बालघाती च सुरापो वृषलीपतिः। मुच्यते सर्वपापेभ्यो यः पठेन्नात्र संशयः। अपुत्रो लभते पुत्रं धनार्थी लभते धनं। विद्यार्थी लभते विद्यां मोक्षार्थी
मोक्षार्थी लभते गतिम् आपदो हरते नित्यं विष्णुस्तोत्रार्थ संपदा यस्त्विदं पठते स्तोत्रं विष्णुपञ्जरमुत्तमं मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति गोसहस्रफलं तस्य वाजपेयशतस्य च अश्वमेधसहस्रस्य फलं प्राप्नोति मानवः सर्वकामं लभेदस्य पठनान्नात्र संशयः जले विष्णुः स्थले विष्णुः पर्वतमस्तके ज्वालामालाकुले विष्णुः सर्वं विष्णुमयं जगत्। अथ श्री शालिग्राम स्तोत्र। अस्य श्री शालिग्राम स्तोत्र मंत्रस्य श्री भगवान् ऋषिः नारायणो देवता अनुष्टुप् छन्दः श्री शालिग्राम स्तोत्र मंत्र जपे विनियोगः। युधिष्ठिर उवाच श्रीदेव देव देवेश देवतार्चनमुत्तमं तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तम। श्रीभगवानुवाच गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे 10 योजन विस्तीर्णा महाक्षेत्रवसुन्धरा शालग्रामो भवेद्देवो देवी द्वारावती भवेत् उभयोः संगमो यत्र मुक्तिस्तत्र न संशयः शालिग्रामशिला यत्र यत्र द्वारावती शिला उभयोः संगमो यत्र मुक्तिस्तत्र न संशयः आजन्मकृत पापानां प्रायश्चित्तं य इच्छति शालिग्रामशिलावारि पापहारि नमोस्तुते अकाल मृत्युहरणं सर्वव्याधिविनाशनं विष्णोः पादोदकं पीत्वा शिरसा धारयाम्यहं शङ्खमध्ये स्थितं तोयं भ्रामितं केशवोपरि अङ्गलग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत् स्नानोदकं पिबेन्नित्यं चक्राङ्कितशिलोद्भवं प्रक्षाल्य शुद्धं तत्तोयं ब्रह्महत्यां व्यपोहति अग्निष्टोम सहस्राणि वाजपेयशतानि च सम्यक् फलमवाप्नोति विष्णोर्नैवेद्यभक्षणात् नैवेद्ययुक्तां तुलसीं च मिश्रितां विशेषतः पादजलेन विष्णोः योष्णाति नित्यं पुरतो मुरारेः प्राप्नोति यज्ञायुतकोटिपुण्यम् खण्डिताः स्फुटिता भिन्ना वह्निदग्धास्तथैव च शालिग्रामशिला यत्र तत्र दोषो न विद्यते न मन्त्रः पूजनं नैव न तीर्थं न च भावना न स्तुतिर्नोपचारश्च शालिग्रामशिलार्चने ब्रह्महत्यादिकं पापं मनोवाक्कायसम्भवं शीघ्रं नश्यति तत्सर्वं शालिग्रामशिलार्चनात् नानावर्णमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं नारायणोद्भवो देवश्चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं कृष्णे शिलातले यत्र सूक्ष्मं चक्रं च दृश्यते सौभाग्यं सन्ततिं धत्ते सर्वसौख्यं ददाति च वासुदेवस्य चिह्नानि दृष्ट्वा पापैः प्रमुच्यते श्रीधरः सुकरे वामे हरिद्वर्णस्तु दृश्यते वराहरूपिणं देवं कूर्माङ्गैरपि चिह्नितं गोपदं तत्र दृश्येत वाराहं वामनं तथा पीतवर्णं तु देवानां रक्तवर्णं भयावहं नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितं शङ्खचक्रगदाकूर्माः शङ्खो यत्र प्रदृश्यते शङ्खवर्णस्य देवानां वामे देवस्य लक्षणं दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं पूर्णद्वारेण संकीर्णा पीतरेखा च दृश्यते छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः चिपिटे च
महादुःखं शूलाग्रे तूरणं ध्रुवं ललाटे शेषभोगस्तु शिरोपरि शुकाञ्चनं चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणं वामपार्श्वे च वै चक्रे कृष्णवर्णस्तु पिङ्गलं लक्ष्मीनृसिंहदेवानां पृथग्वर्णस्तु दृश्यते लम्बोष्ठे च दरिद्रं स्यात् पिङ्गले हानिरेव च लग्नचक्रे भवेद्व्याधिर्विदारे मरणं ध्रुवं पादोदकं च निर्माल्यं मस्तके धारयेत् सदा विष्णोर्दृष्टं भक्षितव्यं तुलसीदलमिश्रितं कल्पकोटिसहस्राणि वैकुण्ठे वसते सदा शालिग्रामशिलाबिन्दुर्हत्याकोटिविनाशनः तस्मात् सम्पूजयेद्ध्यात्वा पूजितं चापि सर्वदा शालिग्रामशिलास्तोत्रं यः पठेच्च द्विजोत्तमः स गच्छेत् परमं स्थानं यत्र लोकेश्वरो हरिः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति दशावतारो देवानां पृथग्वर्णस्तु दृश्यते ईप्सितं लभते राज्यं विष्णुपूजामनुक्रमात् कोट्यो हि ब्रह्महत्यानाम् अगम्यागम्यकोटयः ताः सर्वा नाशमायान्ति विष्णुनैवेद्यभक्षणात् विष्णोः पादोदकं पीत्वा कोटिजन्माघनाशनं तस्मादष्टगुणं पापं भूमौ बिन्दुनिपातनात् अथ श्रीवराह स्तोत्रम् चिदानन्दघनं शुद्धं विश्वमङ्गलकारकं मोक्षहेतुं हि तं विष्णुं वन्दे वाराहरूपिणं नेति नेति श्रुतिर्ब्रूते यस्य रूपं विनिर्णयन् परब्रह्महितं विष्णुं वन्दे वाराहरूपिणं तत्त्वमसीति वक्तारम् आविर्भूतं जगत्पतिं श्रीसद्गुरुं हितं विष्णुं वन्दे वाराहरूपिणं रसातलगतां भूमिं गजः कमलिनीमिव उद्दधारहि तं विष्णुं वन्दे वाराहरूपिणम् अवधीयो हिरण्याक्षं विश्वकण्टकराक्षसं विश्वपालहितं विष्णुं वन्दे वाराहरूपिणं धर्मोद्धारावतारोऽयं सज्जनावनहेतुकं जगत्पतिं हितं विष्णुं वन्दे वाराहरूपिणम् अत्यन्तकरुणासान्द्रं जगदुद्धारकं परं भवतारं हि तं विष्णुं वन्दे वाराहरूपिणं सदैवाक्लिष्टकर्माणं जगतस्थितिहेतवे भवनौकां हि तं विष्णुं वन्दे वाराहरूपिणं श्रीविष्णुदेवार्पणमस्तु।